गकारादि श्रीगणपति सहस्रनाम स्तोत्रम्। अस्य श्रीगणपति गकारादि सहस्रनाम मालामन्त्रस्य दुर्वासा ऋषिः अनुष्टुप् छन्दः। श्रीगणपतिर्देवता गम्बीजं स्वाहा शक्तिः ग्लौं कीलकं मम सकलाभीष्टसिद्ध्यर्थे जपे विनियोगः। न्यासः ॐ अङ्गुष्ठाभ्यां नमः, श्रीतर्जनीभ्यां नमः, ह्रीं मध्यमाभ्यां नमः, क्रीं अनामिकाभ्यां नमः, ग्लौं कनिष्ठिकाभ्यां नमः, गं करतलकरपृष्ठाभ्यां नमः। ॐ हृदयाय नमः, श्रीं शिरसे स्वाहा, ह्रीं शिखायै वषट्, क्रीं कवचाय हुं, ग्लौं नेत्रत्रयाय वौषट्, गम् अस्राय फट्, भुवस्वरोमीति दिग्बन्धः। ध्यानम् ओङ्कारसन्निभमिबान नमिन्दुबालं मुक्ताग्रबिन्दुममलद्युतिमेकदन्तं लम्बोदरं कलचतुर्भुजमादिदेवं ध्यायेन्महागणपतिं मतिसिद्धिकान्तं ध्याये नित्यं गणेशं परमगुणयुतं चित्तसंस्थं त्रिनेत्रम् एकं देवं त्वनेकं परमसुखयुतं देवदेवं प्रसन्नं शुण्डादण्डाढ्यण्डोद्गलित मत्तालिमालं श्रीमन्तं विघ्नराजं सकलसुखकरं श्रीगणेशं नमामि। स्तोत्रम् ॐ गणेश्वरो गणाध्यक्षो गणाराध्यो गणप्रियः गणनाथो गणस्वामी गणेशो गणनायकः गणमूर्तिर्गणपतिर्गणत्राता गणञ्जयः गणपोत गणक्रीडो गणदेवो गणाधिपः गणज्येष्ठो गणश्रेष्ठो गणप्रेष्ठो गणाधिराट् गणराङ्गणगोप्तात गणाङ्गो गणदैवतं गणबन्धुर्गणसुह्यद् गणधीशो गणप्रतः गणप्रियसखः शश्वत् गणप्रियसुह्यत्तदा गणप्रियरतो नित्यं गणप्रीतिविवर्धनः गणमण्डलमध्यस्थो गणकेलिपरायणः गणाग्रणीर्गणेशानो गणगीतो गणोच्चयः गण्यो गणहितो गर्जद् गणसेनो गणोद्वतः गणभीतिप्रमथनो गणभीत्यपहारकः गणनार्हो गणप्रौढो गणभर्ता गणप्रभुः गणसेनो गणचरो गणप्रज्ञो गणैकराट् गणाज्ञो गणनामा च गणपालान तत्परः गणजित् गणगर्भस्थो गणप्रवणमानसः गणगर्वपरिहर्ता गणो गणनमस्कृतः गणाचित्ताङ्गियुगलो गणरक्षणकृत्सदा गणध्यातो गणगुरुर्गणप्रणयतत्परः गणगणपरित्राता गणादिहरणोद्वरः गणसेतुर्गणतो गणकेतुर्गणाग्रगः गणहेतुर्गणग्राही गणानुग्रहकारकः गणानुग्रह भूर्गणा गणवरप्रदः गणस्तुतो गणप्राणो गणसर्वस्वदायकः गणवल्लभमूर्तिश्च गणमूर्तिर्गणेष्ठदः गणसौख्यप्रदाता च गणदुःखप्रणाशनः गणप्रथितनामा च गणाभीष्टकरं सदा गणमन्यो गणख्यातो गणभीतो गणोत्कटः गणपालो गणवरो गणगौरवदायकः गणगर्जितसन्तुष्टो गणस्वञ्जन्तः सदा गणराजो गणश्रीदो गणभयकरः श्रणात् गणमूर्धाभिषिक्तश्च गणसैन्यपुरस्सरः गुणातीतो गुणमयो गुणत्रयविभागकृत् गुणी गुणाकृतिधरो गुणशाली गुणप्रियः गुणपूर्णो गुणाभ्योदिर्गुणभागुण्यदूरगः गुणागुणवपुर्गुणशरीरो गुणमण्डितः गुणस्रष्टा गुणेशानो गुणेशोत गुणेश्वरः गुणसृष्टजगत्सङ्गो गुणस्रङ्गो गुणैकराट् गुणमुख्यो गुणप्रभुष्टो गुणभूर्गुणीकृतचराचरः गुणप्रवणसन्तुष्टो गुणहीनपरात्मुकः गुणैकभूर्गुणश्रेष्ठो गुणज्येष्ठो गुणप्रभुः गुणज्ञो गुणसम्पूज्यो गुणैकसदनं सदा गुणप्रणयवान् गौणप्रकृति गुणभाजनं गुणिप्रणतपादाब्जो गुणिगीतो गुणोज्ज्वलः गुणवान् गुणसम्पन्नो गुणनन्दितमानसः गुणसञ्चारचतुरो गुणसञ्चयसुन्दरः गुणगौरो गुणाधारो गुणसंवृतचेतनः गुणकृद्गुणभृन्नित्यं गुणाज्ञो गुणपारदृक् गुणप्रचारी गुणविवेककृत् गुणाकरो गुणकरो गुणप्रवणवर्धनः गुणगूढचरो
गौणसर्वसंसारचेष्टितः गुणदक्षिणसौहार्दो गुणलक्षणतत्त्ववित् गुणहारी गुणकालो गुणसङ्गसकः गुणसंस्कृतसंसारो गुणतत्त्वविवेचकः गुणगर्भधरो गौणसुखदुःखोदयो गुणः गुणाधीशो गुणलयो गुणवीक्षणलालसः गुणगौरवदाता च गुणदाता गुणप्रदः गुणकृद्गुणसम्बन्धो गुणभृद्गुणबन्धनः गुणहद्यो गुणस्थायी गुणदायी गुणोत्कटः गुणचक्रधरो गौणावतारो गुणबन्धवः गुणबन्धुर्गुणप्रजो गुणप्राज्ञो गुणालयः गुणदाता गुणप्राणो गुणगोपो गुणाश्रयः गुणयायी गुणादायी गुणपो गुणपालकः गुणाह्यतनु गौर्णो गीर्वाणो गुणगौरवः गुणवत्पूजितपदो गुणवत्प्रीतिदायकः गुणवद्गीतकीर्तिश्च गुणवद्वन्द्वसौह्यदः गुणवद्वरदो नित्यं गुणवत्प्रतिपालकः गुणवद्व्रणसन्तुष्टो गुणभद्रचितस्तवः गुणवद्रक्षणपरो गुणवत्प्रणतप्रियः गुणवच्चक्रसञ्चारो गुणवत्कीर्तिवर्धनः गुणवद्गुणचित्तस्थो गुणवद्गुणरक्षकः गुणवत्पोषणकरो गुणवच्चत्रुसूदनः गुणवत्सिद्धिदाता च गुणवद्गौरवप्रदः गुणवत्प्रणवस्वान्तो गुणवद्गुणभूषणः गुणवत्कुलविद्वेष विनाशकरणक्षमः गुणिस्तुतगणो गर्जप्रलयाम्बुदनिस्वनः गजो गजपतिर्गज जद्विविशारदः गजास्यो गजकर्णोत गजराजो गजाननः गजरूपधरो गर्ज गजयूतोद्वरध्वनिः गजाधीशो गजाधारो गजासुरजयोद्वरः गजदन्तो गजवरो गजकुम्भो गजध्वनिः गजमायो गजमयो गजश्रीर्गजगर्जितः गजमयाहारो नित्यं गजपृष्टिप्रदायकः गजोत्पत्तिर्गजत्राता गजहेतुर्गजाधिपः गजमुख्यो गजकुलप्रभरो गजदैत्यः गजकेतुर्गजाध्यक्षो गजसेतुर्गजाकृतिः गजवन्दो गजप्राणो गजसेव्यो गजप्रभुः गजमत्तो गजेशानो गजेशो गजपुङ्गवः गजदन्तधरो गजन्मधुपो गजवेषभृत् गजच्छद्म गजाग्रस्तो गजयायी गजायजयः गजराङ्गजयूतस्थो गजगञ्चकभञ्चकः गर्जितोञ्जितदैत्यासुर्गजितताटविष्टपः गानज्ञो ज्ञानकुशलो ज्ञानतत्त्वविवेचकः ज्ञानश्लाघी गानरसो गानज्ञानपरायणः गानागमज्ञो गानाज्ञो गानप्रवणचेतनः गानकृन्दानचतुरो गानविद्याविशारदः गानध्येयो गानगम्यो गानध्यानपरायणः गानभूर्गानशीलाश्च गानशाली गतश्रमः गानविज्ञानसम्पन्नो गानश्रवणलालसः गानायत्तो गानमयो गानप्रणयवतां सदा गानध्याता गानबुद्धिर्वोत्सुकानां मुनः गानोत्सुको गानभूमिर्गणसीमा गुणोज्ज्वलः गानज्ञानवान् गानमानवान् ज्ञानपेशलः ज्ञानवत्प्रणयो गानसमुद्रो गानभूषणः गानसिन्धुर्गानपरो गानप्राणो गानाश्रयः गानैकभूर्गानहृष्टो गानचतुर्गणैकदृक् ज्ञानमत्तो ज्ञानरुचिर्गानविद्वान् विप्रयः गानान्तरात्मा गानाढ्यो गानाभ्राजत् सुभास्वरः ज्ञानमयो गानधरो गानविद्याविशोधकः गानाहितज्ञो गानेन्द्रो गानलीनो गतिप्रियः गानधीशो गानलयो गानाधरो गतीश्वरः गानवन्मानदो गानभूतिर्गणैकभूतिमान् गानतानारतो गानतानाध्यानविमोहितः गुरुर्गुरुधरश्रोणिर्गुरुतत्त्वार्थदर्शनः गुरुस्तुतो गुरुगुणो गुरुमायो गुरुप्रियः गुरुकीर्तिर्गुरुभुजो गुरुवक्षा गुरुप्रभः गुरुलक्षणसम्पन्नो गुरुद्गोः परात्मुकः गुरुविद्यो गुरुत्राणो गुरुबाहुर्बलोच्चयः गुरुदैत्यप्रणाहरो गुरुदैत्यापहारकः गुरुगर्भहरो गृहपवरो गुरुदर्पः गुरुगौरवदायी च गुरुभीत्यपहारकः गुरुशुण्डो गुरुस्कन्दो गुरुजङ्गो गुरुप्रदः गुरुफालो गुरुगलो
गुरुश्री गुरुवनुत् गुरु गुरुर्गुरुपीनांसो गुरुप्रणय लालसः गुरुमुख्यो गुरुकुलस्थायी गुरुगुणः सदा गुरुसंशयभेत्ता च गुरुमान्यप्रदायकः गुरुधर्मसदाराब्ध्ये गुरुधर्मनिकेतनः गुरुदैत्यकुलच्छेता गुरुसैन्यो गुरुद्युतिः गुरुधर्माग्रगण्येत गुरुधर्मधुरन्धरः गरिष्ठो गुरुसन्तापशमनो गुरुपूजितः गुरुधर्मधरो गौरधर्माधरो गदापः गुरुशास्त्रविचारज्ञो गुरुशास्त्रकृतोद्यमः गुरुशास्त्रार्थनिलयो गुरुशास्त्रलय सदा गुरुमन्त्रो गुरुश्रेष्ठो गुरुमन्त्रफलप्रदः गुरुश्लाघापरो गौरबाणा भानुखण्डावतं संवृत् गुरुप्रसन्नमूर्तिश्च गुरुशापविमोचकः गुरुग्रान्तिर्गुरुमहान् गुरुशासनपालकः गुरुतन्त्रो गुरुप्रज्ञो गुरुभो गुरुदैवतं गुरुविक्रमसञ्चारो गुरुविक्रमः गुरुक्रमो गुरुप्रेष्ठो गुरुपाषाण्डकण्टकः गुरुगर्जितसम्पूर्णब्रह्माण्डो गुरुगर्जितः गुरुपुत्रा प्रियसखो गुरुपुत्रभयापः गुरुपुत्र परित्राता गुरुपुत्र वरप्रदः गुरुपुत्रातिशमनो गुरुपुत्रादिनाशनः गुरुपुत्र प्राणदाता गुरुभक्तिपरायणः गुरुविज्ञानविभवो गौरभानुवरप्रदः गौरभानुस्तुतो गौरभानुत्रासापहारकः गौरभानुप्रियो गौरभानुर्गौरववर्धनः गौरभानुपरित्राता गौरभानुसकस्तदा गौरभानुप्रभो गौरभानुभीतिप्रणाशनः गौरी तेजसमुत्पन्नो गौरी हृदयनन्दनः गौरीस्तनन्दयो गौरी मनोवाञ्छित सिद्धिकृत् गौरो गौरगुणो गौरप्रकाशो गौरभरेवः गौरीशनन्दनो गौरीप्रियपुत्रो गदाधरः गौरीवरप्रदो गौरीप्रणयो गौरसञ्चवी गौरीगणेश्वरो गौरीप्रवणो गौरभावनः गौरात्मा गौरकीर्तिश्च गौरभावो गरिष्ठदृक् गौतमो गौतमीनाथो गौतमी प्राणवल्लभः गौतमाभीष्टवरदो गौतमाभयदायकः गौतमप्रणयप्रश्नो गौतमाश्रमदुःखः गौतमीतीरसञ्चारी गौतमीतीर्थनायकः गौतमापत्परिहारो गौतमादिविनाशनः गोधनो गोपो गोपालप्रियदर्शनः गोपालो गोगणाधीशो गोकश्मलनिर्वर्तकः गोसहस्रो गोपवरो गोपगोपीसुकामः गोवर्धनो गोपान्मगोलवर्धनः गोचरो गोचराध्यक्षो गोचरप्रीतिवृद्धिकुत् गोमी गोकृष्टसन्त्राता गोसन्तापनिवर्तकः गोष्ठो गोष्ठाश्रयो गोष्ठप्रतिर्गोधनवर्धनः गोष्ठप्रिये गोष्ठमयो गोष्ठामयनिवर्तकः गोलोको गोभृद्भर्ता गोसुखावः गोदुग्गणप्रेष्ठो गोदोग्धा गोपायप्रियः गोत्रो गोत्रपतिर्गोत्र प्रभुर्गोत्रभयापः गोत्रवृद्धिकरो गोत्रप्रियो गोत्रार्तिनाशनः गोत्रोद्वारो परो गोत्रप्रवरो गोत्रदैवतं गोत्रविख्यातनामा च गोत्री गोत्रप्रपालकः गोत्रसेतुर्गोत्रकेतुर्गोत्रहेतुर्गतक्लमः गोत्रत्राणकरो गोत्रपतिर् गोत्रेश पूजितः गोत्रभिद्गोत्रभिन्तात्रा गोत्रभिद्वारदायकः गोत्रभित्पूजितपदो गोत्रभिच्चन्नुसूदनः गोत्रभित्प्रीतिदो नित्यं गोत्रभित्तोत्रपालकः गोत्रभिद्वीतचरितो गोत्रभिद्वाचरक्षकः गोत्रभिद्वरदायिक च गोत्रभित्प्रणयस्पदं गोत्रभिद्भयसम्भेता गोत्रभिन्मानदायकः गोत्राभिदोपन्नपरो गोत्रभित्सैन्यनायकः गोत्रादिप्रप्रियो गोत्रपुत्री पुत्रो गिरिप्रियः ग्रन्थज्ञो ग्रन्थकृद्धान्तग्रन्थविद्वन्तविघ्नः ग्रन्थादिर्ग्रन्थसञ्चारो ग्रन्थश्रवणलोलुपः ग्रन्थादीनक्रियो ग्रन्थप्रियो ग्रन्थात्तत्त्ववित् ग्रन्थसंशयसञ्चेता ग्रन्थवक्ता ग्रहाग्रणीः ग्रन्थगीतगुणो ग्रन्थगीतो ग्रन्थादिपूजितः ग्रन्थारम्भस्तुतो ग्रन्थग्राही ग्रन्थार्थपारदृक् ग्रन्थविज्ञानो ग्रन्थसन्दर्शशोधकः ग्रन्थकृत्पूजितो ग्रन्थकरो ग्रन्थपरायणः ग्रन्थपारायणपरो ग्रन्थसन्देहभञ्जकः ग्रन्थकद्वरदाता च ग्रन्थकृदन्त्ववन्नितः ग्रन्थानुरक्तो ग्रन्थज्ञो ग्रन्थानुग्रहदायकः ग्रन्थात्मात्मा ग्रन्थार्थपाण्डितो ग्रन्थसौह्यदः
ग्रन्थपाराङ्गमो ग्रन्थगुणविद्ग्रन्थविग्रहः ग्रन्थसेतुर्ग्रन्थहेतुर्ग्रन्थकेतुर्ग्रहाग्रगः ग्रन्थपूज्यो ग्रन्थगेयो ग्रन्थग्रथनलालसः ग्रन्थभूमिर्ग्रहश्रेष्ठो ग्रहकेतुर्ग्रहाश्रयः ग्रन्थकारो ग्रन्थकारमन्यो ग्रन्थप्रसारकः ग्रन्थश्रमज्ञो ग्रन्थराज्ञो ग्रन्थभ्रमनिवारकः ग्रन्थप्रवणसर्वाङ्गो ग्रन्थप्रणय तत्परः गीतो गीतगुणो गीतकीर्तिर्गीतविशारदः गीतस्वीतयशा गीतप्रणयी गीतचञ्चुरः गीतप्रसन्नो गीतात्मा गीतलोलो गतस्पृहः गीताश्रयो गीतमयो गीतातत्त्वार्थकोविदः गीतासंशयसञ्चेता गीतासङ्गीतशासनः गीतार्थज्ञो गीततन्वो गीतातत्त्वं गीताश्रयः गीतासारो गीताकृति गीताविघ्ननाशनः गीतासक्तो गीतलीनो गीतविगतसज्वरः गीतप्रीतिर्गतालसः गीतवाद्यपटुर्गीतप्रभुर्गीतातत्त्ववित् गीतविवेकज्ञो गीताप्रवणचेतनः गतभीर्गतविद्वेषो गतसंसारबन्धनः गतमायो गतस्त्रासो गतदुःखो गतज्वरः गतास्युहताज्ञाज्ञो गतदुष्टाशयो गतार्तिर्गतसङ्कल्पो गतदृष्टिविचेष्टतः गताहङ्कारसञ्चारो गतदर्पो गताहितः गतिविघ्नो गतभयो गतनिवारकः गतव्यतो गतापायो गतदोषो गते परः गतसर्वविकारोत गतगर्जितकुञ्जरः गतकम्पितभूपष्टो गतरुग्गतकल्मषः गतदैन्यो गतस्थैन्यो गतमानो गतश्रमः गतक्रोधो गतग्लानिर्गतम्लानो गतभ्रमः गत अभावो गतभवो गततत्त्वार्थसंशयः गयासुरश्चेत्ता गयासुरवरप्रदः गयावासो गयानाथो गयावासिनमस्कृतः गयातीर्थफलाध्यक्षो गयायात्राफलप्रदः गयामयो गयाक्षेत्रं गयाक्षेत्रनिवासकृत् गयावासिस्तुतो गायन्म ध्रुवतलसत्कटः गायको गायकवरो गायकेष्टफलप्रदः गायकप्रणयी गाता गायकाभयदायकः गायकप्रवणस्वान्तो गायकप्रथम सदा गायकोद्गीतसम्प्रीतो गायकोत्कटविघ्नः गानगेयो गायकेशो गायकान्तारसञ्चरः गायकप्रियदः शश्वद्गायकादीनविग्रहः गेयो गेयगुणो गेयचरितो गेयतत्त्ववित् गायकत्रासः ग्रन्थो ग्रन्थतत्त्वविवेचकः गाढानुरागो गाढाङ्गो गाढगङ्गाजलोद्वः गाढावगाढजलधिर्गाढप्रज्ञो गतामयः गाढप्रत्यतिसैन्योत गाढानुग्रहतत्परः गाढाश्लेषरसाभिज्ञो गाढानिवृत्तिसाधकः गङ्गाधरेष्टवरदो गङ्गाधरभयापः गङ्गाधर गुरुर्गङ्गाधर ध्यानपरः सदा गङ्गाधरस्तुतो गङ्गाधरराराध्यो गतस्मयः गङ्गाधरप्रियो गङ्गाधरो गङ्गाम्बुसुन्दरः गङ्गाजलस्वास्वादचतुरो गाङ्गनीरपः गङ्गाजलप्रणयवं गङ्गातीरविहारकृत् गङ्गाप्रियो गाङ्गजलावगाहनपरः सदा गन्धमादनसम्भासो गन्धमादनकेलिकृत् गन्धानुलिप्तसर्वाङ्गो गन्धलुब्धम ध्रुवतः गन्धो गन्धर्वराजश्च गन्धर्वप्रियकृत्सदा गन्धर्वविद्यातत्त्वज्ञो गन्धर्वप्रीतिवर्धनः गकारबीजनिलयो गकारो गर्विगुर्वणुत् गन्धर्वगणसंसेव्यो गन्धर्ववरदायकः गन्धर्वो गन्धमाताङ्गो गन्धर्वकुलदैवतं गन्धर्वगर्वसच्चेदा गन्धर्ववरदर्पः गन्धर्वप्रवणस्वान्तो गन्धर्वगणसंसुतः गन्धर्वार्चितपादाब्जो गन्धर्वभयहारकः गन्धर्वाभयदः शाश्वत गन्धर्वप्रतिपालकः गन्धर्वगीतचरितो गन्धर्वप्रणयोत्सुकः गन्धर्वगानश्रवणप्रणयी गर्वभञ्जनः गन्धर्वत्राणसन्नाब्धो गन्धर्वसमरक्षमः गन्धर्वस्त्रीभिराराध्यो गानं गानपट्टु सदा गच्छो गच्छ पतिर्गच्छ नायको गच्छ गर्वः गच्छ राजश्च गच्छेशो गच्छ राजनमस्कृतः गच्छ प्रियो गच्छ गुरुर्गच्छ त्राणकृतोद्यमः गच्छ प्रभुर्
गच्छतरो गच्छ प्रियकृतोद्यमः गच्छ गीतगुणो गच्छ मयार्ता प्रतिपालकः गच्छ दाता गच्छ भर्ता गच्छ बन्धो गुरोर्गुरुः गृत्सो गृत्समदो गृत्समदाभीष्टवरप्रदः गीर्वाणगीतचरितो गीर्वाणगणसेवितः गीर्वाणवरदाता च गीर्वाणभयनाशकृत् गीर्वाणगणसंवीतो गीर्वाणरतिसूदनः गीर्वाणधाम गीर्वाणगोप्ता गीर्वाणगर्भहृत् गीर्वाणतिहरो नित्यं गीर्वाणवरदायकः गीर्वाणशरणं गीतानाम गीर्वाणसुन्दरः गीर्वाणप्राणदो गीर्वाणानि करक्षकः गुहेहा पुरको गन्धमत्तो गीर्वाणपुष्टितः गीर्वाणप्रयुतत्राता गीतगोत्रोगताहितः गीर्वाणसेवितपदो गीर्वाणप्रथितो गलत् गीर्वाणगोत्रप्रवरो गीर्वाणफलदायकः गीर्वाणप्रियकर्ता च गीर्वाणगमसारवित् गीर्वाणगणसम्पत्तिर्गीर्वाणस्य सनापः गीर्वाणप्रणयो गीतग्रहणोत्सुकमानसः गीर्वाणश्रमसंहर्ता गीर्वाणगणपालकः ग्रहो ग्रहपतिर्ग्राहो ग्रहपीडा प्रणाशनः ग्रहस्तुतो ग्रहाध्यक्षो ग्रहेशो ग्रहदैवतं गृहकृत् ब्रह्मभर्ता च ग्रहेशानो ग्रहेश्वरः ग्रहाराध्यो ग्रहत्राता ग्रहगोप्ता ग्रहोत्कटः ग्रहगीतगुणो ग्रन्थप्रणीता ग्रहवन्दितः गर्वी गर्वीश्वरो गर्वो गर्विष्ठो गर्वी गर्वः गवां प्रियो गवां नाथो गवेशानो गवां पतिः गव्यप्रियो गवां गोप्ता गवी सम्पत्तिसाधकः गवीरक्षण सन्नद्धो गवीभयहरक्षणात् गवी गर्भहरो गोदो गोप्रदो गोजयप्रदः गजायुतबलो गण्ड उञ्जन्मत्तमध्रुवत्रः गण्डस्थलगलद्दान मिलन्मत्तालिमण्डितः गुडो गुडप्रियो गुण्डगलद्यानो गुडाशनः गुडाकेशो गुडाकेशसहायो गुडलण्डभृक् गुडबुग्गुण्डबुग्गुन्यो गुडाकेशवरप्रदः गुडाकेशार्चितपदो गुडाकेश सकसदा गदाधरार्चिपदो गदाधारवरप्रदः गदायुधो गदापाणिर्गदायुद्विशारदः गदः गददर्पद्दो गदगर्भप्रणाशनः गदग्रस्तपरित्राता गदाडम्बरकण्डकः गुहो गुहाग्रजो गुप्तो गुहाशायी गुहाशयः गुहप्रीतिर्करो गूढो गूढफल्गो गुणैकदृक् गीर्गीः प्रतिर्गिरिशानो गीर्देवी गीतसद्गुणः गीर्देवो गीःप्रियो गीर्भुर्गीरात्मा गीः प्रियङ्करः गीर्भूमिर्गिरसंयोत गिरिप्रसन्नो गिरीश्वरः गिरीशजो गिरौशायी गिरिराजसुखावः गिरिराचार्जितपदो गिरिराजनमस्कृतः गिरिराजगुहाविष्टो गिरिराजाभयप्रदः गिरिराजेष्टभरदो गिरिराजप्रपालकः गिरिराजसुतासूनुर्गिरिराजजयप्रदः गिरिव्रजवनस्थायी गिरिव्रजचरसदा गर्गो गर्गप्रियो गर्गदेवो गर्गनमस्कृतः गर्गभीतिहरो गर्गवरदो गर्गसंस्तुतः गर्गगीतप्रसन्नात्मा गर्गनन्दकर सदा गर्गप्रियो गर्गमाणप्रदो गर्गरि पञ्चकः गर्गवर्गपरित्राता गर्गसिद्धिप्रदायकः गर्गलानिहरो गर्गश्रमह्यद्गर्गसङ्गतः गर्गाचार्यो गर्गमुनिर्गर्गसम्मानभाजनः गम्भीरो गणितप्रज्ञो गणितागमसारवित् गणको गणकश्लाघो गणकप्रणयोत्सुकः गणकप्रवणस्वान्तो गणितो गणितागमकः गद्यं गद्यमद्यो गद्यपद्यविद्याविशारदः गललज्ञमहानागो गलदर्चिर्गलन्मदः गलत्कृष्टाव्यताहन्ता गलतृष्टिसुखप्रदः गम्भीरनाभिर्गम्भीरस्वरो गम्भीरलोचनः गम्भीरगुणसम्पन्नो गम्भीरगतिशोभनः गर्भप्रदो गर्भरूपो गर्भापद्विनिवारकः गर्भागमनसम्भाषो गर्भदो गर्भशोकनुत् गर्भत्राता गर्भगोप्ता गर्भपुष्टिकरः सदा गर्भाश्रयो गर्भमयो गर्भावयनिवारकः गर्भाधारो गर्भधरो गर्भसन्तोषसाधकः गर्भगौरवसान्धानसाधनं गर्भगर्वहत् गरीयान् गर्वनुद्गर्भमर्दी गरदमर्दकः गरसन्तापशमनो गुरुराज्य सुखप्रदः फलश्रुतिः
नाम्नां सहस्रमुदितं महद्गणपतिरेदं गकारादिगजगद्वन्तं गोपनीयं प्रयत्नतः य इदं प्रयतः प्रातःश्री सन्ध्यं वा पटे नरः वाञ्छितं समवाप्नोति नात्र कार्या नात्र नात्र कार्या विचारणा पुत्रार्ति लभते पुत्रान् धनार्ति लभते धनं विद्यार्ति लभते विद्यां सत्यं सत्यं न संशयः भूर्जत्वचि समालिख्य कुङ्कुमेन समाहितः चतुर्थां भौमवारो च चन्द्रसूर्योपरागके पूजयित्वा गणधीशं यथोक्तविधिना पुरा पूजयेद्यो यथाशक्त्या जुहुयाच्च शमीदलैः गुरुं सम्पूज्य वस्त्रादैः कृत्वा चापि प्रदक्षिणं धारयेद्यः प्रयत्नेन साक्षात् गणनायकः सुराश्चासुरवर्याश्च पिशाचाः किन्नरोरगः प्रणमन्ति सदा तं वै दृष्ट्वा विस्मितमानसः राजा सपति वश्यः स्यात् कामिन्यस्तद्वशो स्थिराः तस्य वंशो स्थिरा लक्ष्मी कदापि न विमुञ्चति निष्कामो यः पठेदेतद् गणेश्वरपरायणः स प्रतिष्ठां परां प्राप्य निजलोकमवाप्नुयात् इदं ते कीर्तितं नाम्नां सहस्रं देवि पावनं न देयं कृपणयात शटाय गुरुविद्विषे दत्त्वा च भ्रंशमाप्नोति देवतायाः प्रकोपतः इति श्रुत्वा महादेवी तदा विस्मितमानसा पूजयामास विदित् गणेश्वरपदद्वयम् इति रुद्रयामले महागुप्तसारे शिवपार्वती संवादे गकारादि श्रीगणपतिसहस्रनामस्तोत्रम्।